ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसह्यसायिने नमो वयं वैश्रवणाय कुर्महे। तमेकामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति। साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयम् समन्तपर्यायी स्यात् सार्वभौमः सार्वायुष अन्तादापरार्धात्। पृथिव्यै समुद्रपर्यन्ताय एकरानिति तदप्येष श्लोको विगीतो मरुतः परिवेष्टारो मरुत्तस्या वसन्गृहे। आवीक्षितस्य कामप्रेर्विश्वे देवाः सभासदैति। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। श्रीशुभं भवतु। ॐ यज्ञेन यज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन् तेहनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः। ॐ राजाधिराजाय प्रसह्यसायिने नमो वयं वैश्रवणाय कुर्महे। तमेकामान् कामकामाय मह्यम् कामेश्वरो वैश्रवणो ददातु। कुबेराय वैश्रवणाय महाराजाय नमः। ॐ स्वस्ति। साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयम् समन्तपर्यायी स्यात् सार्वभौमः सार्वायुष अन्तादापरार्धात्। पृथिव्यै समुद्रपर्यन्ताय एकरानिति